అందరికీ నమస్కారం నా పేరు ప్రణవ్ నేను 66వాయితి చదువుతున్నాను ఇవాళ నేను భగవద్గీతలో 17వ అధ్యాయ పారాయణం చేబోతున్నాను ఓం శ్రీకృష్ణ పరబ్రహ్మనే నమః శ్రీమద్ భగవద్గీత అధ సప్తదశోధ్యాయః శ్రద్ధా త్రేవిభాగ యోగః అర్జునౌవాచ ఏ శాస్త్ర విధి ముత్రజ్య యజంతే శ్రద్ధయాద్వితాః

श्रद्धस्य एव सः यजन्ते सात्विका देवान् यक्ष रक्षांसिराजसाः प्रेतान् भूतगणां स्थान्ये यजन्ते तामसा जनाः असहस्त्रविहितम् घोरम् तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलाङ्गिताः का कर्षयन्तस्य शरीरस्थम् ूतग्रामम चेतसः तान् चैवान्तद्यासुरनिश्चयान् आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तधानम् तेषाम् भेदमिमाम् शृणु आयुसत्त्वफलारोक्ष सुखप्रीतिविवर्धनाः रस्या स्निग्धास्थिराहृत्याः आहारा सात्विकप्रियाः आहा। कत्वा ललवना तृष्णा तीक्ष्णरोक्षविदाहिनः आहार राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामङ्गतरसम् भूतिपर्युषितं च चयत उच्छिष्टमपि चामेढ्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इद्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्दायतु फलं तं भार्दमपि चेवयत् इद्यते भरतस्येष्ट तं यज्ञं विद्धि राजसं विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमाञ्जवं ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते वाक्यं वाक्यम् स्वाध्यायाभ्यसनम् तप उच्यते मनः प्रसादसौम्यत्वम् मौनमात्मविनिग्रहः पावसम् तुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया वरया तप्तम् तपस्तत्रिविध नरैः सात्विकं परिचक्षुते सत्कारमाणपूजार्थम् तपोदम्बेन चेव क्रियते तदिहत् प्रोक्तं राजसम् जलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थम् वा दातव्यमिति नुपकारिणे देशे काले च पात्रे च तत्तानं सात्विकं श्रुतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असस्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तस्सदिति निर्देशः ब्रह्मणस्तिविध स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञकालतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततम् ब्रह्मवादिनां तदित्यनभिसन्धाय फलम् यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाक्षिभिः साधु भावे साधुभावे च सदित्येतत्प्रस्ते कर्मणि तथायुज्यते यज्ञे तपसिदाने च स्थितिस्तदिति चोच्यते कर्म चैव तथीयं सदित्येवाभिधीयते अश्रद्धयाहुतं दत्तं तपस्तत्तं कृतं असदित्युच्यते पार्थ न स तत्प्रेत्यनो इह ॐ तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः श्रीकृष्णार्पणमस्तु